स्वागतं शुभस्वागतं संस्कृतं स्वागतं सुप्रभातं छात्राः। अद्य वयं विद्यालयः इति पाठस्य अभ्यासं पठामः। तत्पूर्वं पाठमेकवारं पठित्वा अभ्यासं पठामः। वेल्कम टू ऑनलाइन क्लासेस my dear students. Today we will discuss about the exercises of the lesson Vidyalaya. Before that, let me read the lesson once. एषः विद्यालयः। अत्र छात्राः शिक्षकाः शिक्षिकाः च सन्ति। एषा सङ्गणकयन्त्रप्रयोगशाला अस्ति। एतानि सङ्गणकयन्त्राणि सन्ति। एतत् अस्माकं विद्यालयस्य उद्यानम् अस्ति। उद्याने पुष्पाणि सन्ति। वयम् अत्र क्रीडामः पठामः च। रुचा, तव नाम किम्? प्रणवः, मम नाम प्रणवः। तव नाम किम्? रुचा, मम नाम रुचा। त्वं कुत्र पठसि? प्रणवः, अहम् अत्र एव पठामि। रुचा, अहम् अपि अत्र एव पठामि। इदानीम् आवां मित्रे स्वः। शिक्षिका, छात्राः यूयं किं कुरुतः? छात्राः, आचार्ये वयं गच्छामः। शिक्षिका, यूयं कुत्र गच्छतः? छात्राः, वयं सभागारं गच्छामः। शिक्षिका, युष्माकं पुस्तकानि कुत्र सन्ति? छात्राः, अस्माकं पुस्तकानि अत्र सन्ति। शिक्षकः, छात्रौ युवां किं कुरुतः? छात्रौ, आचार्य आवां श्लोकं गायावः। शिक्षकः, शोभनं, किं युवां श्लोकं न लिखतः? छात्रौ, आवां लिखावः, पठावः, गायावः, चित्राणि अपि रचयावः। शिक्षकः, बहु शोभनम्। इदानीम् अभ्यासं वयं पठितवन्तः। उच्चारणं कुरुत। अहम् आवां वयं, माम् आवाम् अस्मान्, मम आवयोः अस्माकं, त्वं युवां यूयं, त्वां युवां युष्मान्, तव युवयोः युष्माकम्। निर्देशानुसारं परिवर्तनं कुरुत। वयं गतकक्षायां कृतवन्तः। अहं पठामि बहुवचने वयं पठामः। अहं नृत्यामि वयं नृत्यामः। त्वं पठसि बहुवचने यूयं पठथ। युवां क्रीडतः एकवचने त्वं क्रीडसि। आवां गच्छावः बहुवचने वयं गच्छामः। अस्माकं पुस्तकानि एकवचने मम पुस्तकं। तव गृहं द्विवचने युवयोः गृहे इति भवति। कोष्टकात् उचितं शब्दं चित्वा रिक्तस्थानानि पूरयत। डैश पठामि, अहं पठामि। डैश गच्छतः, यूयं गच्छतः। युवां गच्छतः, क्षम्यताम्, त्वं गच्छसि, युवां गच्छतः, यूयं गच्छथ। युवां गच्छतः। एतत् डैश पुस्तकम्, एतत् मम पुस्तकम्। डैश क्रीडनकानि, युष्माकं क्रीडनकानि। डैश छात्रे स्वः, अस्ति स्तः सन्ति, असि स्तः स्थ अस्मि स्वः स्मः। आवां छात्रे स्वः, आवाम् इति उत्तरं भवति। एषा डैश लेखनी, एषा तव लेखनी। अनन्तराभ्यासः, क्रियापदैः वाक्यानि पूरयत. So, as you know, if the verb is pratham purusha, then names will come. रामः पठति, रामौ पठतः, रामाः पठन्ति. मध्यमपुरुषे त्वं पठसि, युवां पठतः, यूयं पठतः. उत्तमपुरुषे अहं पठामि, आवां पठावः, वयं पठामः. फॉर एग्जाम्पल, रामः सि, रामः ति, रामः पठति ति. You should take the last word ति.
रामौ तः रामाः अन्ति त्वंसि युवां तः यूयं थ अहं मि आवां वः वयं मः like that you can take the hint. Tvam whenever comes it ends with a C, so tvam patasi. Avam whenever comes it ends with vaha, avam gachavaha. Uyam is there, it ends with tha, uyam pashyatha. Whenever aham comes it ends with me, you should see where the me is there. Aham likhami. Yuvam tvam yuvam yuyam, tvam si yuvam thaha, so yuvam kridathaha. Vayam whenever it is there it ends with maha, vayam dhavamaha. Understood? Tvam patasi, avam gachavaha, यूयं पश्यथ, अहं लिखामि, युवां क्रीडथः, वयं मः धावामः इति भवति. उचितपदैः वाक्यनिर्माणं कुरुताम्. एतत् मम गृहम् अथवा एतत् तव गृहम्, एतत् तव गृहम्. युवयोः युवयोः मैत्री दृढा. एषः युष्माकं विद्यालयः, एषः युष्माकं विद्यालयः. तव युवयोः युष्माकम्. एषा एषा मम अध्यापिका, एषा मम अध्यापिका. भारतम् अस्माकं देशः, भारतम् अस्माकं देशः. एतानि आवयोः पुस्तकानि, एतानि आवयोः पुस्तकानि. फर्स्ट ब्लैंक तव, सेकेंड युवयोः, थर्ड युष्माकं, फोर्थ मम, फिफ्थ अस्माकं, सिक्स्थ आवयोः. You have to write. एकवचनस्य बहुवचनपदं बहुवचनस्य एकवचनपदं च लिखत. एषः एकवचनं, एते बहुवचनं, सः एकवचनं, ते बहुवचनं, ताः बहुवचनं, सा एकवचनं, एताः बहुवचनं, सा एषा इति एकवचनं, ताः सा, एताः एषा. त्वम् एकवचनं, यूयं यूयम् इति बहुवचनं, अस्माकम् इति बहुवचनं, मम इति एकवचनं, मम. तव इति एकवचनं, युष्माकम् इति बहुवचनं, तव इति एकवचनं, युष्माकम् इति बहुवचनं. एतानि बहुवचनं, एतत् इति एकवचनं. स्पष्टम्? इदानीं वार्तालापे रिक्तस्थानानि पूरयत. As the conversation was given earlier, like that you have to fill this. Priyam vada is telling to the Shakuntala. Shakuntale, tvam kim karoshi? What are you doing? Then Shakuntala replies, Priyam vade, my dear Priyam vade, aham nrityami. Whenever me comes, it starts with aham. Aham nrityami. Then dash kim karoshi. Tvam kim karoshi. Right? Tvam, what you are doing? Then Priyamvada replies, Priyamvada, Shakuntale. Again she is telling, aham gayami. Aham gayami. I am singing. Kim tvam na gayasi? Are you not singing? Then Shakuntala, Priyamvade, aham na gayami. I don't sing. Aham tu nrityami.
but I dance. Me is coming, say. Whenever me comes, it is aham. If the C comes, it is tvam. Priyam vada. Shakuntale. Kim dash mata nrityati. Kim tava mata nrityati. So, does your mother dance? Then Shakuntala. Yes. Mama Mata api nrityati. My mother is also a dancer. Yours. Does your mother dance? Your Tava. My mother also dances. My means Mama. Priyamvada. Sadhu. Chalavaha. Whenever Vaha is there, it is Avam. Sadhu Avam Chalavaha. Let us move. Very easy. Last exercise. Let us see. Kha. Upayuktena arthena saha yojayata. So you should find out the meanings. Sa means she. Sa means she who is away. Huh? So let us see. Sa is in the feminine gender, स्त्रीलिंग में है. सा is वह स्त्रीलिंग. तानी those. तत्ते तानी those. It is in napumsakalinga. That is वे napumsakalinga. अस्माकम is ours. हमारा. अस्माकम means हमारा. अस्माकम देशः भारतदेशः. यूयम all of you. त्वम युवाम यूयम आप सभी. Is it there? तुम सब. It is there. तुम सब. All of you. Then आवाम we both. We both means हम दोनों. Mama, it is mine. Mera. Mama means mera. Yuvayoho, which belongs to both of you. तुम दोनों का. युवयोहो तुम दोनों का. तवा yours. तुम्हारा. तवा means तुम्हारा. I hope it is very clear. So with this we have come to the end of the lesson, that is Vidyalaya. In the next we will come with a beautiful story. The name of the lesson will be Bakasya Pratikara. Very beautiful story. भवतु शुभदिनं भवतु अनुदिनं. धन्यवादाः. गृहे एव तिष्ठन्तु. स्वस्थाः जीवन्तु.